अपामार्जनस्तोत्रम्। दालभ्य उवाच भगवन् प्राणिनः सर्वे विषरोगाद्युपद्रवैः दुष्टग्रहोपघातैश्च सर्वकालमुपद्रुताः आभिचारिककृत्याभिस्पर्शरोगैश्च दारुणैः सदा सम्पीड्यमानास्ते तिष्ठन्ति मुनिसत्तम येन कर्मविपाकेन ग्रहरोगाद्युपद्रवाः न भवन्ति नृणान्तन्मे यथावद्वक्तुमर्हसि। पुलस्त्य उवाच जनार्दनं भूतपतिं जगद्गुरुं स्मरन्मनुष्यः सततं महामुने दुष्टान्यशेषाण्यपहन्ति सद्यो निःशेषकार्याणि च साधु साधयेत् व्रतोपवासैर्यैर्विष्णुर्नान्यजन्मनितोषितः तेन रामुनिशार्दूलग्रहरोगादिभागिनः यैर्न तत्प्रवणं चित्तं सर्वदेव नरैः कृतं विषग्रहज्वराणान्ते मनुष्यादाल्भ्यभागिनः आरोग्यं परमामृद्धिं मनसा यद्यदिच्छति तत्तदाप्नोत्यसन्दिग्धं परत्राच्युततोषकृत नाधीन प्राप्नोति न व्याधिन्न विषग्रहबन्धनं कृत्यास्पर्शभयं वापि तोषिते मधुसूदने सर्वदुष्टशमस्तस्य सौम्यास्तस्य सदाग्रहाः देवानामप्यधृष्योऽसौ तुष्टो यस्य जनार्दनः यः समः सर्वभूतेषु यथात्मनि तथा परे उपवासादिना येन तोषितो मधुसूदनः तोषिते तत्र जायन्ते नराः पूर्णमनोरथाः अरोगाः सुखिनो भोगान् भोक्तारो मुनिसत्तम न तेषां शत्रवो नैव स्पर्शरोगाभिचारिकं ग्रहरोगादिकं वापि पापकार्यं न विद्यते अव्याहतानि कृष्णस्य चक्रादीन्यायुधानि च रक्षन्ति सकलापदभ्यो येन विष्णुरुपासितः अनाराधितगोविन्दा येन दुःखभागिनः दालभ्य उवाच अनाराधितगोविन्दा येन दुःखभागिनः तेषां दुःखाभिभूतानां यत्कर्तव्यं दयालुभिः पश्यद्भिः सर्वभूतस्थं वासुदेवं महामुने समदृष्ट्या ऋषिकेशं तन्मे ब्रूह्य विशेषतः। पुलस्त्य उवाच तद्वक्ष्यामि मुनिश्रेष्ठ समाहितमनाः शृणु रोगदोषहरन्नॄणामुरुपापप्रणाशनं सौवर्णं रजतं ताम्रं मृण्मयं वा नवं मृढम् अव्रणं कलशं शुद्धं स्थापयेत् तण्डुलोपरि तत्रोदकं समानीय शुद्धं निर्मलमेव च एकं शतं कुशान् साग्रान् स्थापयेत् कलशोपरि विरिञ्चिना सहोत्पन्न परमेष्ठी निसर्गज नुद सर्वाणि पापानि दर्भस्वस्तिकरो भव कुशमूले स्थितो ब्रह्मा कुशमध्ये जनार्दनः कुशाग्रे शङ्करं विद्यात्रयो देवाः कुशे स्थिताः गृहीत्वा तु समूलाग्रान् कुशान् शुद्धानुपस्पृशेत् मार्जयेत् सर्वगात्राणि कुशाग्रैर्दाल्भ्यशान्तिकृत शरीरे यस्य तिष्ठन्ति कुशोत्था जलबिन्दवः नश्यन्ति तस्य पापानि गरुडेनेव पन्नगाः विष्णुभक्तो विशेषेण शुचिस्तद्गतमानसः रोगग्रहविशार्तानां कुर्याच्छान्तिमिमां शुभां वराहन्नारसिंहं च वामनं विष्णुमेव च ध्यात्वा समाहितो भूत्वा दिक्षु नामानि विन्यसेत् नारसिंहं समभ्यर्च शुचौ देशे कुशासने दिग्रक्षाञ्च ततः कुर्याद्विष्णुभक्तः समाहितः मन्त्रैरेतैर्यथालिङ्गं कुर्याद्दिग्बन्धमादितः पूर्वे नारायणः पातु वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु वामदेवस्तथोत्तरे ईशान्यां वामनश्चैव तथाग्नेयां जनार्दनः नैरृत्यां पद्मनाभश्च वायव्याञ्चैव माधवः ऊर्ध्वं गोवर्धनो देवो ह्यधरायां त्रिविक्रमः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु केशवः जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यान्नारसिंहश्च सर्वतः पातु केशवः एवं कृत्वा तु दिग्बन्धं विष्णुं सर्वत्र संस्मरेत् अव्यग्रचित्तः कुर्वीत न्यासकर्म यथाविधि
अङ्गुष्ठाग्रे तु गोविन्दन्तर्जन्यान्तु महीधरं मध्यमायां हृषीकेशमनामिक्यां त्रिविक्रमं कनिष्ठिक्यान्यसेद्विष्णुं करमध्ये तु माधवं हृन्मध्ये चिन्तयेद्देवं परमात्मानमीश्वरं नृसिंहं मणिबन्धे च करपृष्ठे जनार्दनं कृते च वैष्णवे न्यासे सर्वपापैः प्रमुच्यते एवन्यासं करे कृत्वा पश्चादङ्गेषु विन्यसेत् शिखायां केशवन्यस्य मूर्ध्नि नारायणं न्यसेत् ललाटे माधवन्यस्य गोविन्दं तु भ्रुवोर्न्यसेत् चक्षुर्मध्ये न्यसेद्विष्णुं श्रवणे मधुसूदनं त्रिविक्रमं कपोले तु वामनं कर्णमूलयोः नासारन्ध्रद्वये चैव श्रीधरं कल्पयेद्बुधः उत्तरोष्ठे ऋषिकेशं पद्मनाभं तथाधरे दामोदरं दन्तपङ्क्तौ वाराहं चुबुके तथा जिह्वायां वासुदेवं च तालौ तु गरुडध्वजं वैकुण्ठं कण्ठमध्ये तु ह्यनन्तं नासिकोपरि दक्षिणे तु भुजे विप्रविन्यसेत् पुरुषोत्तमं वामे भुजे महाभागं राघवं हृदि विन्यसेत् हरिन्नाभौ तु विन्यस्य स्तनयोः पीतवाससं पीताम्बरं सर्वतनौ हरिन्नाभ्यां तु विन्यसेत् करे तु दक्षिणे विप्र ततः सङ्कर्षणं न्यसेत् वामे रिपुहरं विद्यात् कटिमध्ये पराजितं पृष्ठे क्षितिधरं विद्यादच्युतं स्कन्धयोर्द्वयोः वक्षस्थले माधवं तु कुक्षोश्च योगशायिनं योगीशं दक्षिणे पार्श्वे वामपार्श्वे श्रियः पतिम् आन्त्रेषु वासुदेवं च गुदमध्ये व्ययन्यसेत् स्वयंभुवं मेढ्रमध्ये ह्युर्वोश्चैव गदाधरं जानुमध्ये चक्रधरं जङ्घयोरच्युतं न्यसेत् पादयोः पुष्कराक्षं च सर्वतो विश्वरूपिणं गुल्फयोर्नारसिंहं च पादपृष्ठे मितौजसम् अङ्गुल्यां श्रीधरन्यस्य पद्माक्षं सर्वसन्धिषु नखेषु माधवन्यस्य न्यसेदुपादतलेच्युतं रोमकूपे गुडाकेशं कृष्णौ रक्तास्थिमज्जसु मनोबुद्धिरहङ्कारचित्तेऽन्यस्य जनार्दनम् आपादमस्तकं चैव प्रद्युम्नं कल्पयेद्बुधः पूजाकाले तु देवस्य स्नानकाले तथैव च होमारम्भे च कर्तव्यं त्रिसन्ध्यासु च नित्यशः एवन्यासविधिं कृत्वा स्वयं नारायणो भवेत् तनुर्विष्णुमयी तस्य यावत् किञ्चिन्न भाषते एवन्यासविधिं कृत्वा यत्कार्यं शृणु तद्विज पादमूले तु देवस्य शङ्खं विन्यस्य निर्मलं वनमालां हृदिन्यस्य सर्वदेवाभिपूजितां गदां वक्षस्थलेन्यस्य चक्रं विन्यस्य पृष्ठतः श्रीवत्साङ्कन्यसेद्मूर्ध्नि पञ्चाङ्गं कवचन्यसेत् ह्रीं नमो भगवते विष्णवे केशवाय सर्वक्लेशापहर्त्रे हृदयाय नमः ह्रीं नमो भगवते विष्णवे केशवाय सर्वक्लेशापहर्त्रे शिरसे नमः ह्रीं नमो भगवते विष्णवे केशवाय सर्वक्लेशापहर्त्रे शिखायै नमः ह्रीं नमो भगवते विष्णवे केशवाय सर्वक्लेशापहर्त्रे कवचाय नमः ह्रीं नमो भगवते विष्णवे केशवाय सर्वक्लेशापहर्त्रे नेत्रत्रयाय नमः ह्रीं नमो भगवते विष्णवे केशवाय सर्वक्लेशापहर्त्रे अस्त्राय नमः इति दिग्बन्धः विष्णुरूर्ध्वमधः पातु वैकुण्ठो वै दिशो दश पातु मां सर्वतो रामो धन्वी चक्री च केशवः अपामार्जनकोऽन्यासः सर्वव्याधिविनाशनः आत्मनश्च परस्यापि विधिरेष उदाहृतः वैष्णवेन तु कर्तव्यः सर्वसिद्धिप्रदायकः जपप्रारम्भकाले तु ह्यपामार्जनकं परं ततो जपेदिदं दाल्भ्य सर्वरोगविनाशनम् आयुरारोग्यमैश्वर्यं ज्ञानविद्वत्फलं लभेत् यद्यच्छुभतरं लोके तत्सर्वं प्राप्नुयान्नरः अभयं सर्वभूतेभ्यो विष्णुलोकं स गच्छति
अस्य श्री अपामार्जनस्तोत्रमन्त्रस्य पुलस्त्यो भगवान् ऋषिः अनुष्टुप्तृष्टुबृहत्यश्छन्दांसि श्रीवराहो नृसिंहो वामनो विष्णुर्देवता हरयजमानस्य दुरितम् इति बीजम् अच्युतानन्तगोविन्देति शक्तिः तप्तहाटककेशान्तेति कीलकम् ज्वलत्पावकलोचनेति कवचम् वज्रायुधनखस्पर्शेति व्यापकम् हां हां हुं हुं फट् इत्यस्त्रं मम यजमानस्य ज्वरसन्निपातादिपीडाशमनार्थम् अपामार्जनस्तोत्रजपे विनियोगः। अथ ध्यानं नीलोत्पलदलश्यामं पीताम्बरधरं हरिं शङ्खचक्रगदापाणिं ध्यात्वा पामार्जनं जपेत। बृहत्तनुं बृहद्गात्रं बृहद्दंष्ट्रं सुशोभनं समस्तवेदवेदाङ्गैर्युक्ताङ्गैर्भूषणैर्युतम् उद्धृत्य भूमिं पातालाद्धस्ताभ्यामुपगृह्य च आलिङ्ग्य भूमिं शिरसा मूर्ध्नि जिध्रन्तमच्युतं रत्नवैडूर्यमुक्ताभिर्भूषणैरुपशोभितं पीताम्बरधरं देवं शुक्लमाल्यानुलेपनं त्रयस्त्रिंशत्कोटिदेवैः स्तूयमानं मुदान्वितं ऋषिभिः सनकाद्यैश्च स्तूयमानं दिवानिशं नृत्यद्भिरप्सरोभिश्च गीयमानं च किन्नरैः इत्थं ध्यात्वा तथात्मानं जपेन्नित्यमतन्द्रितः सुवर्णमण्डपान्तस्थं पद्मं ध्यायेत् सकेसरं सकर्णिकैर्दलैश्चैवह्यष्टाभिः परिशोभितं कलङ्करहितं देवं पूर्णचन्द्रार्बुदप्रभं तडित्समानशोभावत्कण्ठलालेन शोभितं श्रीवत्साङ्कितवक्षस्थं तीक्ष्णदंष्ट्रसुलोचनं जपाकुसुमसङ्काशं रक्तहस्ततलान्वितं पद्मासनसमारूढं योगपद्मसमन्वितं पीतवस्त्रपरिधानं शुक्लवस्त्रोत्तरीयकं कटिसूत्रेण हैमेन नूपुरेण विराजितं वनमालादिशोभाढ्यं मुक्ताहारोपशोभितं सपङ्कजं चतुर्हस्तं तत्पत्रायतलोचनं प्रातः सूर्यसमाभ्यां वैकुण्डलाभ्यां विराजितम् अनेकसूर्यसङ्काशं मुकुटाटोपमस्तकं शङ्खचक्रगृहीताभ्यामद्बाहुभ्यामथान्ययोः केयूरकान्तिसंस्पर्धिमुद्रिकारत्नशोभितं जानूपरिन्यस्तकरद्वन्द्वं रत्ननखाङ्कितं जङ्घाभरणसंस्पर्धि विस्फूर्जत्कङ्कणत्विषं चतुर्थी चन्द्रसङ्काशं सुदंष्ट्रं मुखपङ्कजं मुक्ताफलाभसुमहद्दन्तावलिविराजितं चम्पकाकुसुमाभं च सुनासामुखपङ्कजम् अतिरक्तोष्ठवदनं व्यात्तास्यमतिभीषणं वामाङ्कस्थश्रियायुक्तं शान्तिदां तुङ्गरोहिणीम् अर्हणीं चक्रपादां च सुनासां शुभलक्षणां शुभ्रूं सुकेशीं सुश्रोणीं सुभुजान् द्विभुजाननां सुप्रतिष्ठां शुभ्रदन्तीं चतुर्हस्तां विचिन्तयेत् दुकूलां चैव चार्वङ्गीं हरिणीं सर्वकामदां तप्तकाञ्चनसङ्काशां सर्वाभरणभूषितां सुवर्णकलशप्रख्यपीनोन्नतपयोधरां गृहीतमातुलिङ्गाभ्यामदुबाहुभ्यामथान्ययोः गृहीतपद्मयुगुलजाम्बूनदकरान्विताम् एवं देवीं नृसिंहस्य वामाङ्कोपरि संस्मरेत् देवं च कर्णिकामध्ये काम्ये नित्ये च कर्मणि आत्मानं च नृसिंहस्य शरीरं संस्मरेदपि हेमाद्रिशिखिराकारं शुद्धस्फटिकसन्निभं पूर्णचन्द्रनिभं देवं द्विभुजं वामनो स्मरेत् सूर्यकोटिप्रतीकाशं चन्द्रकोटिसुशीतलं ज्वलत्कालानलप्रख्यं तडित्कोटिसमप्रभं सुन्दरं पुण्डरीकाक्षं किरीटेन विराजितं षोडशस्त्रीसहस्रैश्च गन्धर्वाप्सरसाङ्गणैः चतुर्मुखाद्यैर्देवेशैस्तोत्राराधनतोषितैः त्र्यम्बको वै महादेवो नृत्यते सन्निधौ हरेः अजिनदण्डकमण्डलुमेखलारुचिरपावनवामनमूर्तये
मितजगत्त्रितयाय जितारये निगमवाक्पटवे बटवे नमः। शान्तं पद्मासनस्थं सकलशशिनिभं श्रीपतिं कोमलाङ्गं हस्ते पीयूषकुम्भं दधियुतकवलं हस्तपद्मे दधानं पीतं वस्त्रं दधानं कटकमुकुटयोर्हारकेयूरमालां नानालङ्कारयुक्तं स्फटिकमणिनिभं वामनं नौमि नित्यम् अभ्रश्यामशुभ्रयज्ञोपवीति सत्कौपि नः पीतकृष्णाजनश्रीः छत्रीदण्डी पुण्डरीकायताक्ष पायाद्देवो वामनो ब्रह्मचारी अतिसुविमलगात्रं रुक्मपात्रस्थमन्नं सुललितदधिखण्डं पाणिना दक्षिणेन कलशममृतपूर्णं वामहस्ते दधानं तरति सकलदुःखं वामनं भावयेद्यः क्षीरसागरकल्लोलसितरक्ततनूं शुभं मणिमुक्तामये रम्ये सकान्तं संस्थितं शुभं शुभ्रमेघविनिर्मुक्तं सुधासिक्तं सुसुन्दरम् एकनामानमात्मानं कृत्वा पामार्जनं जपेत। ह्रीं नमः परमार्थाय पुरुषाय महात्मने नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। अरूपबहुरूपाय व्यापिने परमात्मने नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। निष्कल्मषाय शुद्धाय ध्यातृपापहराय च नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। नारायणाय देवाय विश्वेशायेश्वराय च नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। सच्चिदानन्दरूपाय योगिने परमात्मने नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। वराहाय नृसिंहाय वामनाय महात्मने नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। गोविन्दपद्मनाभाय वासुदेवाय विष्णवे नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। दामोदराय देवाय अनन्ताय महात्मने नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। जनार्दनाय कृष्णाय उपेन्द्रश्रीधराय च नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। हिरण्यगर्भपतये हिरण्यकशिपुच्छिदे नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। भक्तप्रियाय विभवे विश्वक्सेनाय शार्ङ्गिणे नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। चक्रहस्ताय शूराय तार्क्ष्यपत्राय धीमते नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। अधोक्षजाय दक्षाय मत्स्याय मधुसूदिने नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। दैत्यादय उपेन्द्राय भूतानां जीवनाय च नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। विष्टरश्रवसे तस्मै क्षीराम्भोनिधिशायिने नमस्कृत्वा प्रवक्ष्यामि यत्तत्सिद्ध्यतु मे वचः। नारसिंहमहोग्रेश तस्मै तुभ्यं नमो नमः। वराहेश नृसिंहेश वामनेश त्रिविक्रम हयग्रीवेश सर्वेश ऋषिकेश हराशुभम् अपराजितचक्राद्यैश्चतुर्भिः परमायुधैः अखण्डितानुभावैश्च सर्वदुःखहरो भव। हरयजमानस्य दुरितं दुष्कृतं दुरुपासितं मृत्युबाधार्तिभयदन्दुरिष्टस्य च यत्फलं परापध्यानसंस्थानं प्रयुक्तं चाभिकारिकं गरस्पर्शमहारोगप्रयुक्तं जरयत्वरं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। हरये वासुदेवाय नमः कृष्णाय शार्ङ्गिणे नमः पुष्करनेत्राय केशवायादिचक्रिणे नमः कमलकिञ्जल्कपीतनिर्मलवाससे महाहवरिपुस्कन्धधृष्टरूपाय चक्रिणे दंष्ट्रोद्धृतक्षितिधृते त्रिमूर्तिपतये नमः। महायज्ञवराहाय शेषभोगोरुषायिने तप्तहाटककेशान्तज्ज्वलतपावकलोचन वज्रायुधनखस्पर्श दिव्यसिंह नमोऽस्तु ते।
आधिव्याधिमहाभीति महादुःखनिवारण अपार नरसिंहेश दिव्यसिंह नमोऽस्तु ते। श्रीनृसिंहो दिव्यसिंहः सर्वारिष्टार्तिदुःखः एकवीरोद्भुतबलो मन्त्रयन्त्रैकभञ्जनः सर्वत्र रक्षमान्नाथ भयेभ्यश्चाग्निलोचन प्रसादात्तव देवेश नमांहिंसतु हिंसकाः तीक्ष्णैर्नखाग्रैर्यमुरो विदार्यत्रात्वासुरान् दैत्यपतिं जघान सुदर्शनं पद्मगदाञ्च शङ्खं बिभ्रन् नृसिंहोऽस्तु ममाभयाय काश्यपायातिह्रस्वाय ऋग्यजुस्सामरूपिणे तुभ्यं वामनरूपाय क्रमतेगान्नमो नमः वराहाशेषदुष्टानि सर्वपापफलानि वै मर्दमर्दमहादंष्ट्रमर्दमर्दमहीधर नारसिंहकरालास्य दन्तप्रान्तनखोज्ज्वल भञ्ज भञ्ज निनादेन दुष्टान्यस्यार्तिनाशन ऋग्यजुस्सामगर्भाभिर्वाग्भिर्वामनरूपधृक् प्रशमौ सर्वदुःखानि नयत्वाशु जनार्दनः अस्य श्रीज्वरमन्त्रस्य कालाग्निर्ऋषिः अनुष्टुप्छन्दः महादेवो देवता सकलज्वरोपशान्त्यर्थे जपे विनियोगः भस्मायुधाय विद्महे एकदंष्ट्राय धीमहि तन्नोज्वरः प्रचोदयात् त्रिपादभस्मप्रहरणस्त्रिशिरारक्तलोचनः समे प्रीतसुखं दद्यात् सर्वामयपतिर्ज्वरः आद्यन्तवन्तः कवयः पुराणाः सूक्ष्मा बृहन्तो ह्यनुशासितारः सर्वान् ज्वरान् घ्नन्तु ममानिरुद्धप्रद्युम्नसङ्कर्षणवासुदेवाः कुबेरते मुखं रौद्रं दन्दिनानन्दमावह ज्वरमृत्युभयं घोरं विशनाशय मे ज्वरम् अङ्गवङ्गकलिङ्गेषु सौराष्ट्रमगधेषु च वाराणस्याञ्च यद्दत्तं किन्न स्मरसि रे ज्वर श्रीकण्ठक्रोधसम्भूतसुरासुरनमस्कृत नित्यं क्रतुरिपुः शीघ्रं सुखं वितर मे ज्वर येषाञ्चतुर्णां मन्त्राणामयुतो जप ईरितः योऽसौ सरस्वतीतीरे ह्यपुत्रो ब्राह्मणो मृतः यवादिकृतपद्मेषु समाह्वयामि पूज्य च त्रिरात्रज्वरनाशाय ददाम्येतत्तिलोदकं येषु मन्त्रेषु याः प्रोक्ता देवतास्तास्तु तर्पयेत् ताम्रपात्रे तिलान् कृत्वा गन्धपुष्पाक्षतादिभिः शुद्धोदकेन शुद्धात्मा सहस्रपरिसङ्ख्यया आवाह्य पूजयित्वा तु स्थण्डिले चोपकल्पिते होमं चाथ प्रकुर्वीत क्षीराज्येनाम्रपल्लवैः आद्यन्तमन्त्रैः स्वाहान्तैर्दशमन्त्रैश्च मन्त्रवित् एवं कृते ज्वराः सर्वे प्रशमय्यान्त्यशेषतः न बाधन्ते पुनस्तानि दुष्टादीनां परिग्रहात् आयुरारोग्यमैश्वर्यं ज्ञानं वित्तं फलं लभेत् यद्यच्छुभतरं लोके तत्सर्वं प्राप्नुयान्नरः ऐकाहिकं द्व्याहिकं च तथा त्रिदिवसज्वरं चातुर्थिकं तथात्युग्रं तथैव सततज्वरं दोषोत्थं सन्निपातोत्थं तथैवागन्तुकज्वरं शमन्नयाशु गोविन्द छिन्दि छिन्द्याशु वेदनां नेत्रदुःखं शिरोदुःखं दुःखं चोदरसम्भवम् अतिकासमतिश्वासमतितापं सवेपथुं गुदघ्राणाङ्घ्रिरोगांश्च कुष्ठरोगं तथा क्षयं कामलादींस्तथा रोगान् प्रमेहांश्चातिदारुणान् भगन्धरातिसारांश्च मुखरोगांश्च वल्गुलीन् चित्रादीन्नखरोगांश्च त्वगस्थ्यन्तर्बहिस्थितान् अश्मरीमूत्रकुच्छ्रांश्च रोगानन्यांश्च दारुणान् ये वातप्रभवा रोगा ये च पित्तसमुद्भवाः कफोद्भवाश्च ये रोगा ये चान्ये सान्निपातिकाः आगन्तुकाश्च ये रोगा लूता विस्फोटकादयः ते सर्वे प्रशमय्यान्तु वासुदेवमपार्जिताः विलयं यातु ते सर्वे विष्णोरुच्चारणेन तु क्षयं गच्छन्त्वशेषास्ते चक्रेणाभिहता हरेः अच्युतानन्तगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम् अच्युतेति मनः पूतमनन्तेति वचस्तथा
गोविन्देति तनुः पूता त्वज्ञाता ज्ञानपातकैः अच्युतानन्तगोविन्द परमानन्दमाधवं ह्रीं नमः सम्पुटीकृत्य जपन्नेव मधोक्षजं सत्यं सत्यं पुनः सत्यमुत्क्षिप्य भुजमुच्यते वेदशास्त्रात् परन्नास्ति न देवः केशवात् परः स्थावरं जङ्गमं वापि कृत्रिमं चापि यद्विषं दन्तोद्भूतं नखोद्भूतमाकाशप्रभवं विषं लूतादिप्रभवं यच्च विषमत्यन्तदुःखदं शमन्नयाशु तत्सर्वं कीर्तितोऽसि जनार्दन ग्रहान् प्रेतग्रहांश्चैव तथा वैडाकिनीग्रहान् मुखमण्डलिकान् घोरान् रेवतीं वृद्धरेवतीं वृद्धाख्यांश्च ग्रहाश्चोग्रांस्तथा मातृग्रहानपि बालस्य विष्णोश्चरितं हन्तु बालग्रहानिमान् नारसिंहस्य ते दृष्ट्या दग्धा ये चापि यौवने सटाकलालवदनो नारसिंहो महाबलः ग्रहानशेषान् सर्वेषां खादखादाग्निलोचन वृद्धानां ये ग्रहाः केचिद्ये च बालग्रहाः क्वचित् नारसिंहमहासिंहज्ज्वालामालोज्ज्वलानन अमीशान् देवदेवेश धनुर्ग्रहणमोक्षणात् ये रोगा ये महोत्पाता यद्विषं ये महाग्रहाः अत्यन्तपातसम्भूता ये कौटिल्यसमुद्भवाः यानि चक्रूरभूतानि ग्रहपीडाश्च दारुणाः शस्त्रक्षतेषु ये दोषा ज्वालागर्दभकादयः यानि चान्यानि भूतानि प्राणिपीडाकराणि वै तानि सर्वाणि सर्वात्मन् परमात्मन् जनार्दन किञ्चिद्रूपं समस्थाय वासुदेवाशु नाशय क्षिप्त्वासुदर्शनं चक्रं ज्वालामालातिभीषणं सर्वदुःखोपशमनं कुरु देवपराच्युत सुदर्शनमहाज्वाल छिन्धि छिन्ध्याशु वेदनां सुदर्शनमहाचक्र गोविन्दस्य वरायुध सुदर्शनमहावेग कोटिसूर्यसमप्रभ त्रैलोक्यरक्षाकर्ता त्वं दुष्टदानवमर्दवं तीक्ष्णधारमहावेग छिन्धि छिन्धि महाज्वर छिन्धि छिन्धि महाव्याधिं छिन्धि छिन्धि महाज्वरं छिन्धि वातं च लूतां च छिन्धि घोरं महद्विषं रुजन्दाहं च शूलं च निमिषज्वालगर्दभं सुदर्शनस्य मन्त्रेण ग्रहायान्तु दिशो दश ह्रीं नमो भगवते भो भो सुदर्शन दुष्टं दारय दारय दुरितं हन हन पापं मथ मथ आरोग्यं कुरु कुरु हां हां हुं हुं फट् ठः ठः हननो द्विषः त्रैलोक्यरक्षाकर्ता त्वम् आज्ञापय जनार्दन ह्रीं नमो भगवते भो भो सुदर्शन चक्रायुधाय महाशस्त्रास्त्रराजाय भूतेभ्यो भयन्नाशय नाशय छिन्धि छिन्धि परमन्त्रान् परयन्त्रान् परतन्त्रान् जारणमारणादि छेदय छेदय हुं फट् नमः ह्रीं नमो भगवते गरुडध्वजाय एह्येहि सर्वज्वरभयं चक्रेण छिन्धि छिन्धि भिन्धि भिन्धि मुद्गरशङ्खचक्रगदापद्मखड्गैः सर्वज्वरभयं हर हर नाशय नाशय मामामरणमचिरेण रक्ष रक्षाकर्ता त्वम् आज्ञापय जनार्दन हुं फट् नमः ह्रीं त्रौं ह्रौं सुदर्शनमहायन्त्रराज धग धग नितान्त भयङ्करान् छिन्धि छिन्धि भिन्धि भिन्धि विदारय विदारय परमन्त्रान् परतन्त्रान् अभिचारान् ग्रासय परमन्त्राणि दुष्टचेटककर्ण मारी महामारी ग्रहवेतालपिशाच्च भूतप्रेतादीन् भक्षय भक्षय सर्वभूतानि त्रासय त्रासय नमः ह्रीं अचक्राय विचक्राय सुचक्राय असुरान्तकचक्राय सर्वलोकरक्षणाय चक्राय सुदर्शनाय अस्त्रराजाय हुं फट् नमः सर्वदुष्टानि रक्षांसि क्षयं यातु विभीषया प्राच्यां रक्ष प्रतीच्यां च दक्षिणोत्तरयोस्तथा ईशान्ये च तथाग्नेय्यान्नैरृत्यां च महादिशं वायव्यां सर्वभूतेभ्यः सदा रक्षां करोत्वसौ रक्षां करोतु सर्वत्र श्रीनृसिंहस्वगर्जितैः
भुवि दिव्यन्तरिक्षे च पार्श्वतः पृष्ठतोऽग्रतः व्याघ्रसिंहवराहेषु अग्निचोरभयेषु च रक्षां करोतु भगवान् बहुरूपी जनार्दनः। यथा विष्णुर्जगत्सर्वं सदेवासुरमानुषं तेन सत्येन सकलं दुष्टमस्य प्रशाम्यतु। यथा विष्णौ स्मृते सद्यः क्षयं यातीह पातकं तेन सत्येन सकलं दुष्टमस्य प्रशाम्यतु। यथा यज्ञेश्वरो विष्णुर्वेदान्तेष्वपि गीयते तेन सत्येन सकलं दुष्टमस्य प्रशाम्यतु। परमात्मा यथा विष्णुर्वेदान्तेष्वपि गीयते तेन सत्येन सकलं दुष्टमस्य प्रशाम्यतु। यथा योगेश्वरो विष्णुर्वेदान्तेष्वपि गीयते तेन सत्येन सकलं दुष्टमस्य प्रशाम्यतु। शान्तिरस्तु शुभं चास्तु प्रणश्यत्वसुखं च यत् वासुदेवशरीरोत्थैः कुशैः सम्मार्जितो मया अपामार्जनगोविन्दो नरनारायणः सदा ममास्तु सर्वदुःखानां प्रशमो वचनाद्धरेः। शान्ताः समस्तरोगास्ते ग्रहाः सर्वे विषाणि च भूतानि प्रशमय्यान्तु संस्मृते मधुसूदने। एतत् समस्तलोकेषु भूतग्रहभयेषु च अपामार्जनकं शस्त्रं विष्णोर्नामाभिमन्त्रितम्। यथा चक्रायुधं विष्णोर्यथा शूलं हरस्य च यथा वज्रं सुरेन्द्रस्य तथा विप्रकरे कुशाः। एते कुशा विष्णुशरीरसम्भवा जनार्दनाग्रे स्वयमेव चागताः। हतं मया दुष्टमशेषमस्य स्वस्थो भवत्वेषवचो यथा हरेः। शान्तिरस्तु शिवं चास्तु दुष्टमस्य प्रशाम्यतु। यदस्य दुरितं किञ्चित् तत्क्षिप्तं लवणार्णवे स्वास्थ्यमस्य सदैवास्तु ऋषिकेशस्य कीर्तनात्। यत एवागतं पापं तत्रैव प्रतिगच्छतु। एतद्रोगादिपीडासु जन्तूनां हितकाम्यया त्रिसन्ध्यं जपते यस्तु सर्वरोगैः प्रमुच्यते। विष्णुभक्तेन कर्तव्यम् अपामार्जनकं परम् अनेन सर्वदुःखानि प्रशमय्यान्त्यसंशयम्। सर्वभूतहितार्थाय कुर्यात्तस्मात् सदैव हि कुर्यात्तस्मात् सदैव ह्योन्नम इति शक्तिबीजम्। य इदं धारयेद्विद्वान् श्रद्धाभक्तिसमन्वितः ग्रहांस्तन्नोपसर्पन्ति न रोगा न च राक्षसाः। धन्यो यशस्वी शत्रुघ्नस्तवोऽयं मुनिसत्तम पठतां शृण्वतां चापि ददाति परमाङ्गतिं। स्तोत्रराजमिदं नाम अपामार्जनकं हरेः। विष्णुभक्तेन कर्तव्यं ब्रह्महत्याविनाशनं। विष्णोः प्रीतिकरं स्तोत्रं यः पठेन्नियमेन तु तस्य तुष्यति गोविन्दो मनसा चिन्तितं लभेत। जन्मकोटिकृतं पापं पठनादेव नश्यति गोसहस्रफलं तस्य परं पदमवाप्नुयात्। दाल्भो नाम महाभागः पुलस्त्यो ब्रह्मनन्दनः तयोः संवादसम्भूतम् अपामार्जनकं परम् इति श्रीविष्णुधर्मोत्तरपुराणे दाल्भ्यपुलस्त्यसंवादे अपामार्जनौ स्तोत्रम्। श्रीकृष्णार्पणमस्तु।